हरि ओम् सर्वेषां पुनरपि स्वागतम्। तर्हि एतावता किमागतं यत् ञाप् इति विशेषणं सोः एव भवति, तिस्योः न भवति इति तत्र मूले मनोरमाकारेणापि उक्तं। तत्र कारोऽपि सहमतिं प्रददाति यत् ज्ञापः विशेषणं सु इत्येव, न तु टीसी। किमर्थम् इत्युक्तौ असम्भवः इति तत्र असम्भवस्य पुनः कारणं आदौ तु उक्तं किमुक्तं यत् आवन्तात् ङन्तात् यद्यपि असम्भवः आवन्तात् तु सम्भवति इति। अगङ्गात् अगङ्गाः इत्यादिषु सम्भवो दृश्यते इति। अनन्तरं तदपि मास्तु एतद् नास्ति इति उक्तं तेन। तादृशः प्रयोगः एव न भवति इति उक्तम्। किञ्चित् अग्रे गच्छामः। तर्हि एतावता निष्कर्षः अयम् आगतः। एतावता प्रत्याख्यानं नास्ति। एतावता निष्कर्षः कः आगतः इत्युक्ते यद् भाष्यम् आश्रित्य एतानि नापेक्षन्ते इति, एतानि पदानि अस्मिन् सूत्रे नापेक्षन्ते इति। द्विहल् ग्रहणम्, अपृक्तग्रहणं, तीसि ग्रहणं नापेक्षते इति उक्त्वा अतः तिस्योः तीसि इति विशेषणं न भवति इति उक्तं। तीसि इति विशेषणं न भवति। तत्र मध्ये कैश्चित् उक्तं यत् असम्भवादपि विशेषणं न भवति इति। वस्तुतः किम् आश्रित्य विशेषणं न भवति इति उक्तं? तद् भाष्यमाश्रित्य विशेषणं न सम्भवति इति उक्तमासीत्। मध्ये कैश्चित् उक्तं यद् असम्भवोऽपि अस्ति, ङन्तादावन्तात् तीसि इत्यनयोः सम्भव एव नास्ति इति कृत्वा विशेषणं न भवति इति उक्तमासीत्। तस्य समाधानत्वेन तत्र तथा उक्तम्। मूलकारेण तु समर्थनं प्रदर्शितं। तत्र शब्दरत्नकारेण तु तादृशः प्रयोगः न भवति इति उक्तम्। संभवति आवन्तात् तीसि संभवति। अग्रे इदानीं तद्भाष्यमाश्रित्य, तद्भाष्ये विशेषणं न सम्भवति इत्यत्र सपक्षः आगतः। न अत्र अयं निष्कर्षः ज्ञापोः सो इति सूत्रम् उचितम् इत्युक्ते तद् भाष्ये एतेषां ग्रहणं नापेक्षते इति उक्तमासीत्। केषां ग्रहणं? हल् द्वयस्य ग्रहणं नापेक्षते, अपृक्तग्रहणं नापेक्षते, तीसि इति ग्रहणं नापेक्षते। सम्भवः नास्ति इति अन्यैः कैश्चित् उक्तमासीत् यत् तत् सम्भवप्रदर्शनावसरे अगङ्गात् अगङ्गाः इति प्रयोगः प्रदर्शितः। तावता भाष्यकारस्य तु एतेषां पदानाम् अपेक्षा नास्ति इति तत्तु न उच्चिष्टं खलु, तत्तु न बाधितं खलु, तद्वाक्यं तु न बाधितं खलु। किमिति? सम्भवः अस्ति, सम्भवमात्र प्रदर्शनं वाक्यं तत्, परन्तु भाष्यकृता यत् उक्तम् एतानि पदानि अस्मिन् सूत्रे नापेक्षन्ते इति तदाश्रित्य इदानीं ज्ञापोः सु इति वक्तुम् उचितम् इति वदति। तत्र सम्भवप्रदर्शनार्थं तद्वाक्यम् एतादृशः प्रयोगः अस्ति, अतः सम्भवस्तु अस्ति, अतः सम्भवः नास्ति इति कृत्वा विशेषणं न भवति इति वक्तुं न शक्यते। भाष्यकृता तेषां ग्रहणं न कृतम् इति कृत्वा विशेषणं न भवति इति एतावता अवगतम्? अवगतम् इदानीं? यथञ्च तर्हि इदानीं द्विहल् ग्रहणं नापेक्षते, अपृक्तग्रहणं नापेक्षते, तीसि अपि नापेक्षते इति उक्त्वा तर्हि ज्ञापोः सु इत्येव सूत्रे
तदग्रे पुनः प्रतिपादयति तस्य हल् ग्रहणस्य प्रयोजनम् अविनोत्र अविवाह भवान् इत्यादिषु प्रयोगः तदपि अन्यथा साधयति तदपि अन्यथा साधयति इदानीं मूले एव साधयति एतावता तर्हि भाष्यकृतां यः आशयः आसीत् द्विहल् ग्रहणं नापेक्षते अप्रक्तग्रहणं नापेक्षते तीसी नापेक्षते इति तस्मात् ज्ञापोः सु इत्येव सूत्रं भवतु इति अत्र अयं निष्कर्षः ज्ञापः सोः इत्येव सूत्रम् उचितम् इति कोऽपि पठति वा मूलं कोऽपि पठति अत्रायं निष्कर्षः ज्ञापस्सोरित्येव सूत्रमुचितम् न च सुराः सुरासौ इत्यादौ धातोः सकारे अतिप्रसङ्गः ज्ञाभ्यां साहचर्यात् प्रत्ययाप्रत्ययोः इति परिभाषया च प्रत्ययस्यैव सोर्ग्रहणात् राजा अत्र अयं निष्कर्षः तर्हि इदानीं भाष्यकाराणां यः आशयः आसीत् यत् एतानि पदानि अस्मिन् सूत्रे नापेक्षन्ते तद् भाष्यमाश्रित्य इदानीं ज्ञापोः सोः इत्येव सूत्रम् उचितम् इति ननु एवं सति तर्हि सुराः सुरासु इत्यादि धातुसम्बन्धीयः सु तस्यापि लोपापत्तिः खलु यतोहि पूर्वं भवद्भिः किम् उक्तमासीत् ति सि इति साहचर्येण सु अपि प्रत्येव गृह्यते इति उक्तम् सुरा इत्यत्र सुलोपः कथं वारितः आसीत् ति सि इति प्रत्ययसाहचर्यात् सु अपि किं भवति प्रत्ययेव भवति इति उक्तमासीत् इदानीं तिस्योः ग्रहणं यदि सूत्रे नास्ति तर्हि तत्साहचर्यात् सु इति प्रत्ययस्यैव ग्रहणम् इति वक्तुं कथं शक्यते तर्हि सुराः सुलोपस्तु प्राप्नोति खलु अवगतम् अवगतम् अवगतं नावगतं पूर्वं सुराः इत्यत्र सुलोपः कथं वारितः आसीत् तिस्योः इत्यत्र तिस्योः साहचर्येण सु अपि प्रत्ययेव गृह्यते अत्र सुराः इत्यत्र सु इति प्रत्ययः नास्ति धातुसम्बन्धिषु अस्ति इति कृत्वा लोपो न भवति इति सुलोपः वारितः आसीत् इदानीं यदि भाष्यकृता तिस्योः ग्रहणं न क्रियते तत्साहचर्यात् इति प्रत्ययः इति वक्तुं न शक्यते खलु तदानीं लोपस्तु प्राप्नोति खलु खलु तदेव उच्यते न च सुराः सुरासो इत्यादौ धातोः सकारे अतिप्रसङ्गः सकारेपि सुलोपः प्राप्यते यदि तीसि ग्रहणं नास्ति तर्हि तत्साहचर्येण सु इति प्रत्ययस्यैव ग्रहणम् इति वक्तुं न शक्यते तस्मात् तत्र अतिप्रसङ्गः अर्थात् सुलोपः प्राप्नोति इति अतिप्रसङ्गः खलु इति चेत् ज्ञाभ्यां साहचर्यात् किं वदति अत्र ज्ञापोः इति सूत्रमस्ति खलु इदानीं सूत्रस्वरूपं कथमस्ति ज्ञापोः सोः इति तर्हि ज्ञाप् इति किमस्ति सः प्रत्ययः ङि आप् इति प्रत्ययः अतः तत्साहचर्यात् सु अपि प्रत्ययः एव गृह्यते पूर्वं कयोः साहचर्यात् प्रत्ययः इति अङ्गीकृतः तिस्योः साहचर्यात् इदानीं किं वदति ज्ञापोः साहचर्यात् सु अपि अत्र प्रत्ययेव गृह्यते तावता सुलोपः न भवति यतोहि सुराः इत्यत्र प्रत्ययसकारः नास्ति धातुसकार इति कृत्वा ज्ञापोः साहचर्यात् प्रत्ययस्य ग्रहणं किञ्च प्रत्ययप्रत्ययोः प्रत्ययस्य ग्रहणम् इति परिभाषया अत्र प्रत्ययसम्बन्धी एव सुकारः तिस्योः अभावेपि प्रत्ययस्यैव सु इत्यस्य ग्रहणं न तु धातुसम्बन्धी सकारः तेन सुलोपापत्तिः नास्ति साहचर्यात् प्रत्ययाप्रत्यय इति परिभाषया च प्रत्ययस्यैव स्वरग्रहणात् अग्रे मूलम् अयं प्रसङ्गः अवगतः किमर्थम् अयं प्रसङ्गः आगतः तिस्योः अभावे सोः लोपः स्यात् खलु इति चेत् स्वरलोपः न भवति अग्रे राजेत्यादौ न लोपस्तु न सम्बुद्ध्योः इति ज्ञापकेन साधित एव इदानीं प्रत्येकं पदस्य चारिदार्थ्यं प्रदर्शयति इदानीम् इमानि पदानि नापेक्षन्ते इति उक्तं खलु हल् द्वयं नापेक्षते अपृक्तग्रहणं नापेक्षते दीर्घग्रहणं नापेक्षते तीसि नापेक्षते इति उक्तं खलु तर्हि नापेक्षते इत्यस्य वक्तव्यं खलु प्रयोजनं वक्तव्यम् उदाहरणं वक्तव्यं खलु अतः आदौ तिस्योः अग्रहणेपि हानिः नास्ति इति अनेन प्रदर्शितम् इदानीं
हल प्रथम हल ग्रहणस्य प्रयोजनं प्रदर्शितम् आसीत् किं राजा इत्यत्र न लोपः न स्यात् इति। तदपि भवति कथं भवति इति वदति। राजा इत्यादौ न लोपस्तु नङि सम्मुद्यो इति ज्ञापकेन साधित एव। प्रथम हल ग्रहणाभावे किं स्यात् संयोगान्तस्य लोपः यदि स्यात् तर्हि न लोपदृष्ट्या संयोगान्तलोपः असिद्धः भवति तेन न लोपः न भवति इति खलु आक्षेपः आसीत्। स च दोषः पूर्वमेव वारितः। कथं वारितः? नङि सम्मुद्यो इत्यत्र सम्बुद्धिग्रहणेन संयोगान्तलोपः नासिद्धः, सिद्ध एव। यदि सिद्धः तर्हि नकारस्य लोपः भवति। अतः प्रथम हल ग्रहणस्य प्रयोजनं यत् न लोपः न भवति इति उक्तं तत्तु पूर्वमेव वादितः। अतः प्रथम हल ग्रहणं नापेक्षते। प्रथम हल ग्रहणस्य अपरमपि प्रयोजनम् अग्रे प्रदर्शितमासीत्। किं किं प्रयोजनम्? अभिनोत्र इत्यत्र अविवर्भवान् तदग्रे तदपि अन्यथा साधयति। आदौ यत् प्रयोजनम् उक्तं तत्तु पूर्वमेव अस्माभिः साधितं यत् नङि सम्मुद्यो इत्यत्र सम्बुद्धिग्रहणेन संयोगान्तलोपः नासिद्धः इति ज्ञापितः। तेन ज्ञापनेनैव न लोपः सिद्ध्यति। राजा इत्यत्र न लोपो न भवति इति यः आक्षेपः कृतः सः आक्षेपः पूर्वमेव वारितः। इदानीम् अग्रे राजा इत्यादौ न लोपस्तु नङि सम्मुद्यो इति ज्ञापकेन साधित एव। किञ्च अग्रे किञ्च अभिनोत्रेति उत्तमपि सूपपादम्। तर्हि प्रथम हल ग्रहणस्य अपरं प्रयोजनम् अभिनोत्र इत्यत्र उत्वं न स्यात् इति खलु उक्तं। तदपि सूपपादं हल ग्रहणाभावेपि सूपपादं। कथम् इति चेत् संयोगान्तलोपो रोरुत्वे इति सिद्धकाण्डे पाठात्। संयोगान्तलोपो रोरुत्वे इति सिद्धकाण्डे पाठात्। हरिवो मेदिनं त्वेति यथा उदाहरणमपि प्रदर्शयति। इदानीं सिद्धकाण्डे यथा नमूने इत्यादिषु सिद्धकाण्डे तत्र अयमपि पक्षः आगतः। कः पक्षः? संयोगान्तलोपो रोः उत्वे, अर्थात् रोः उत्वे कर्तव्ये। रोः उत्वे कर्तव्ये संयोगान्तलोपः सिद्धो भवति। संयोगान्तलोपः सिद्धो भवति। पूर्वं किमर्थं हल ग्रहणं कृतम्? अभिनोत्र रोः उत्वे कर्तव्ये असिद्धः भवति इति कृत्वा उत्तमं न स्यात्, पूर्वरूपमपि न स्यात् आरोपः आसीत्। परन्तु इदानीं सिद्धकाण्डे इदं वार्तिकं पठितं। किमिति? संयोगान्तलोपो रोः उत्वे कर्तव्ये संयोगान्तलोपः सिद्धः भवति। यदि सिद्धः भवति तर्हि इदानीम् अभिनर् अत्र इत्यत्र मध्ये यः सकारः आसीत् यस्य संयोगान्तस्य लोपेन लोपः कृतः सः इदानीं लोपः सिद्धः एव। यदि सिद्धः तर्हि व्यवधानं नास्ति इति कृत्वा उत्वं वक्तुं शक्यते। उत्वं कृत्वा पूर्वरूपमपि वक्तुं शक्यते। प्रथम हल ग्रहणस्य प्रयोजनं यत् प्रदर्शितम् आसीत् अभिनो अत्र इत्यत्र उत्वं न स्यात्, अतः प्रथम हल ग्रहणम् अपेक्षते इति तदिदानीम् अनेन वार्तिकेन साध्यते। तस्मात् तदर्थमपि हल ग्रहणं नापेक्षते खलु। अस्य वार्तिकस्य उदाहरणान्तरं इदं दृढार्थम् इदं वार्तिकम् अपेक्षते। संयोगान्तलोपे रोः उत्वे इति वार्तिकम् अपेक्षते इत्येतदर्थम् अपरम् उदाहरणं प्रदर्शयति। हरिवो मेदिनं त्व इति। हरिशब्दात् मतु प्रत्यये कृते, हरिशब्दात् मतु प्रत्यये कृते हरिमत् इति जाते छन्दसीरः इत्यनेन अत्र मकारस्य वकारः भवति। नुमागमश्च अस्ति। एवं च हरिवन्नत् किं जातं? हरिवन्त् इति जातम्। इदानीं तकारस्य संयोगान्तलोप इत्यनेन लोपो भवति। तकारस्य संयोगान्तलोप इत्यनेन लोपः। तर्हि किम् अवशिष्टं? हरिवन् इति उक्तम्। इदानीं नकारस्य मतुवसोरु सम्बुद्धौ इत्यनेन किं भवति? तेन सूत्रेण किं भवति? रकारस्य नकारस्य रुत्वं। हरिवन् इत्यत्र यः नकारः तस्य रुत्वं भवति। रुत्वे पुनः
अग्रे मेदिनम् अस्ति इति कृत्वा हसिच इत्यनेन पुनः उत्वे गुणे च हरिवो मेदिनम् इति भवति। इदानीं कस्य उदाहरणम् एतत् दत्तं? संयोगान्तलोपः सिद्धः रोः उत्वे कर्तव्यः। अस्य उदाहरणं किमर्थम् इत्युक्ते इदानीं यदि संयोगान्तलोपः असिद्धः स्यात् हरिवन्नत् इति अवस्थायां तकारस्य केन लोपः कृतः भवद्भिः? यदि सः असिद्धः स्यात् तर्हि अत्र उत्वं किञ्च गुणं कृत्वा हरिवो इति कर्तुं शक्यते स्म वा? म अग्रे अस्ति इति कृत्वा हसिच इति भवति। इदानीं यदि संयोगान्तलोपः यदि असिद्धः स्यात् तर्हि तकारः यः लुप्तः संयोगान्तलोपेन सः यदि असिद्धः स्यात् तर्हि इदानीम् उत्वं कर्तुं न शक्यते स्म। परन्तु उत्वं तत्र कृतं। मतुवस्वरूपसम्बन्धो कुत्र अस्ति? पूर्वमेव संयोगान्तलोपः अष्टमाध्यायस्य द्वितीयपादे अस्ति। अयं तर्हि मतुवस्वरूपसम्बन्धः असिद्धं खलु? सिद्धमेव परन्तु उत्वे कर्तव्ये नास्ति खलु? उत्वे कर्तव्ये नास्ति। अतः हसिच इति। एवं च उत्वे कर्तव्ये संयोगान्तलोपः रोः उत्वे कर्तव्ये रोः उत्वे कर्तव्ये संयोगान्तलोपः सिद्धः इति एतदर्थं तु वार्तिकमपेक्षते खलु। अतः अनेन वार्तिकेनैव अभिनो इत्यत्रापि किं जायते? हलग्रहणाभावेपि संयोगान्तलोपस्य सिद्धत्वात् तत्र दोषो नापद्यते। अतः दोषो भवति तदर्थं प्रथमहलग्रहणम् अपेक्षते इति वक्तुं न शक्यते। अतः प्रथमहलग्रहणस्य प्रयोजनम् आदौ राजा इत्यत्र न लोपः न स्यादिति उक्तमासीत् तदपि अन्यथा सिद्धम्। अभिनो इत्यत्र उत्वं न स्यादिति उक्तमासीत् तदपि अन्यथा सिद्धम्। अवशिष्टम् अस्ति इदानीम् अभिभर् इत्यत्र तलोपः न स्यादिति खलु। यतोहि रात्सस्य इत्यनेन रेफात् परस्य सस्येव लोपो भवति इति न स्यात् संयोगान्तलोप इत्यनेन लोपः न स्यात् तदर्थं प्रथमहलग्रहणम् अपेक्षते इति उक्तमासीत् तदपि अन्यथा इदानीं साधयति। अग्रे इदं वार्तिकम् अवगतम्? संयोगान्तलोपः रोः उत्वे कर्तव्ये संयोगान्तलोपः सिद्धः भवति। अस्तु अग्रे अभिभर्भवान् इत्यत्रापि न दोषः। रात् सस्य इत्यत्र तकारस्यापि प्रश्लेषेण सस्य यदि छेदात्। इदानीम् अभिभर्भवान् इत्यत्रापि रेफात् परस्य तकारस्य लोपो भवितुं नार्हति संयोगान्तस्य लोप इत्यनेन यतोहि रात्सस्य इति नियमः प्रवर्तते तत्र। अतः तदर्थं प्रथमहलग्रहणम् अपेक्षते इति उक्तमासीत्। इदानीं तदपि मास्तु। किमर्थम् इत्युक्ते रात्सस्य इत्यत्र सस्य इति एवं छेदः क्रियते चेत् सस्य इति क्रियते चेत् रात् परस्य तस्य सस्येव लोपः भवति इति एवम् अर्थः भवति। एवं च रेफात् परस्य तकारस्यापि लोपो भवति सकारस्यापि लोपः। तेन अभिभर् इत्यत्रापि रेफात् परस्य तकारस्य लोपः सुलभः एव खलु। तदर्थं हलग्रहणस्य अपेक्षा नास्ति खलु। तर्हि प्रथमहलग्रहणस्य प्रयोजनं यत् सर्वं तथा कल्प्यते अग्रे पुनः हलग्रहणस्य प्रयोजनं प्रदर्शयति। अतः हलग्रहणस्य प्रयोजनम् अग्रे प्रदर्शयति। अवगतवान् भवतां प्रश्नः अवगतवान्। वस्तुतः रात्सस्य इत्यत्र तकारप्रश्लेषः अस्ति वा इति अन्यत्र दोषः स्यादिति इति खलु। अस्यां दशायां तथा एवम् अन्यथा साधयितुं यतोहि हलग्रहणस्य यत् प्रयोजनम् उक्तं तत् अन्यथा प्रतिपादयितुं शक्यते। अतः
हलग्रहणं नापेक्षते। अग्रे पुनः हलग्रहणस्य आवश्यकतां वदति, हलग्रहणम् अपेक्षते। एवं च रात्सस्य इत्यत्र तकारस्यापि प्रश्लेषेण सस्य इति छेदात् इदानीं तलोपः सुलभः अनेनैव, अतः हलग्रहणं मास्तु, प्रथम हलग्रहणं मास्तु इति। अस्तु अग्रे। ननु उकास्रदित्यादौ संयोगादिलोपः स्यात् इति चेन्न दत्वे कृते तदप्राप्तेः। ननु उखास्रत्, उखास्रत् इति शब्दः, उखास्रस् इति शब्दः, उखास्रश् इति शब्दः, उखायाः स्रंसते, उखायाः स्रंसते, उखा नाम तदेव, तस्मात् स्रंसते, तस्मात् पतति इत्यर्थः। उखायाः स्रंसते इत्यर्थे उखास्रस् इति शब्दः, तस्मात् परः सुविभक्ति। इदानीं स इत्यवस्थायां यदि हलग्रहणं नास्ति, संयोगान्तलोपः एव कर्तव्यः खलु। वस्तुतः संयोगान्तलोपात् प्राक् को संयोगाद्यनन्ते च इत्यनेन प्रथमसकारस्य लोपापत्तिः खलु। प्रथमसकारस्य लोप अवगम्यते प्रश्नः? पुनः एकवारम्। उखास्रस् इति शब्दः, तस्मात् सुविभक्तिः, उखास्रस् प्लस् स इत्यवस्थायां हलग्रहणं मास्तु। सलोपः संयोगान्तलोपः, संयोगान्तस्य लोपः इत्यनेन खलु कर्तव्यः। तस्मात् प्रागेव उखास्रस् इत्यवस्थायां, उखास्रस् प्लस् स इत्यवस्थायां को संयोगाद्यरन्ते च, संयोगादो यः विद्यमान यः सकारः, तस्य सकारस्य अर्थात् प्रकृतिभूतस्य, प्रकृत्यावयवभूतस्य यः सकारः, तस्य लोपापत्तिः खलु। भवति वा न वा? ननु उखास्रत् इत्यादौ संयोगादिलोपः स्यात् इति चेत् न दत्वे कृते तदप्राप्तेः। वस्तुतः तत्र उखास्रत् इतः उखास्रस् शब्दात् सुप्रत्यये कृते सकारस्य स्थाने दकारः भवति, अतः सकारादि न लभ्यते। केन दकारः भवति? एकः स्पष्टं वदति। साधु। एवं च तेन सूत्रेण, संसु इति अस्ति एव सूत्रे, अतः तेन सूत्रेण सकारस्य स्थाने दकारः भवति खलु। यदि दकारः भवति चेत् इदानीं संयोगादौ सकारः न लभ्यते एव, सकारादौ न लभ्यते एव, तस्मात् संयोगादिलोपः भवति इति वक्तुं तु न शक्यते खलु। तदग्रे प्रतिपादयति। ननु उखास्रत् इत्यादौ संयोगादिलोपः स्यात् इति चेत् न दत्वे कृते तदप्राप्तेः। दकारः भवति, अतः सकारादि न लभ्यते, तस्मात् सलोपप्राप्तिः नास्ति इति। असिद्धं दत्वं, ननु दत्वं, दत्तविधायकं सूत्रं किमस्ति? तत् सूत्रम् असिद्धं खलु। कस्य दृष्ट्या? को संयोगाद्यरन्ते इति सूत्रदृष्ट्या असिद्धं। कुत्र अस्ति सूत्रसङ्ख्या? किञ्चित् वदतु, स्पष्टं भवति सर्वेषाम्। वसुस्रंसु अनन्तरं को संयोगाद्यरन्ते। अष्टमाध्यायस्य द्वितीये पादे वसुस्रंसु इति सूत्रमस्ति, द-विधायकं सूत्रं, 270तमं सूत्रं। अनन्तरं पूर्वमेव अस्ति खलु। तर्हि तद्दृष्ट्या परं शास्त्रम् असिद्धं भवति। अतः द-विधायकं सूत्रं वसुस्रंसु इति सूत्रं किं स्यात्? असिद्धं स्यात्। यदि असिद्धमस्ति चेत् सकारः दृश्यते एव, को संयोगादिलोप इति सूत्रेण सकारादिलोपः प्राप्यते एव खलु। अवगम्यते वा न वा? असिद्धं दत्वम् इति चेत् तदपि न। सिद्धकाण्डे वस्वादिषु दत्वम् इति पाठात्। सिद्धकाण्डे वस्वादिषु दत्वं सिद्धमेव भवति। यद्यपि वस्तुतः असिद्धं, परन्तु सिद्धकाण्डे दकारस्य वसुस्रंसु इत्यनेन विधीयमानस्य दकारस्य सिद्धत्वं प्रतिपाद्यते।
यदि सिद्धत्वं प्रतिपाद्यते तदानीम् आदौ सकारः न लभ्यते, तस्मात् सकारलोपो भवति इति वक्तुं तु न शक्यते। तदर्थं हलग्रहणमपेक्षते इत्यपि वक्तुं न शक्यते। वस्वादिषु दत्तम् इति पाठात् ननु अग्रे असिद्धं दत्त्वमिति चेन्न सिद्धकाण्डे वस्वादिषु दत्त्वम् इति पाठात् ननु अपदान्तत्वात् ननु अपदान्तत्वात् दत्त्वं न स्यादिति चेन्न सौ अपि पदं भवति इति पक्षाश्रयणात्। इदानीं दत्तं सौ ननु अपदान्तत्वात् दत्त्वं न स्यात् खलु। दत्त्वविधायकं सूत्रं वसुस्रंसु कुत्र विदधाति दत्त्वं पदान्ते विदधाति। इदानीम् इदं न पदं खलु एतावता उखास्वस् इत्यवस्थायां सुविभक्तो किमिति पठितप्रायः अयं पूर्वस्यापि पदसंज्ञा सुविभक्तो पूर्वस्यापि पदसंज्ञा भवति इति रामशब्दान्ते दधिशेचो इत्यादि षत्वनिवारणप्रसङ्गे प्रत्याख्यानपक्षे सपक्षः पठितः सौ अपि पूर्वस्यापि पदसंज्ञा भवति। अस्तु तावत्पर्यन्तं गच्छामः। तर्हि एतावता तर्हि दविधायकं सूत्रं कुत्र विदधाति पदान्ते विदधाति। इदानीम् एतत् न पदं खलु उखास्रस् इति न पदं खलु एतावता इति चेत् नास्ति, तदपि पदमेव। कथं पठतु। सावपि पदं भवति इति पक्षाश्रयणात् सुविभक्तौ अपि पूर्वस्य पदसंज्ञा भवति। केन भवति? स्वादिष्वसर्वनामस्थाने इत्यत्र असर्वनामस्थाने इति योगविभागं प्रकल्प्य यचिभम् इत्यत्र यचि इति अनुवर्त्य किं क्रियते, कथम् अर्थः प्रकल्प्यते? सर्वनाम एकेन वक्तव्यम्। सर्वनामस्थाने यदि पदत्वं नास्ति चेत् तत् यजादौ एव। सर्वनामस्थाने परे यदि पदत्वं नास्ति तत् कुत्र? यजादौ एव। तर्हि इदानीं सु तत् किं यकारादि भवति वा अजादि भवति वा? न भवति चेत् पदसंज्ञा भवति खलु। एवम् अर्थः प्रकल्प्यते चेत् सर्वनामस्थाने परे यदि पदसंज्ञा न भवति तद् यजादौ एव, तद् यजादौ एव। अर्थात् यजादि भिन्नस्थले पदसंज्ञा भवति इत्यर्थः। सु यजादि भवति वा? यकारादि न भवति, अजादि अपि न भवति। एवं च एवम् अर्थप्रकल्पने सुविभक्ति परेपि पूर्वस्य किं भवति? पदसंज्ञा भवति। यदि पदसंज्ञा अस्ति तर्हि दकारविधाने न कापि क्षतिः। दकारः न भवति, पदान्ते एव खलु विधीयते, अत्र पदान्तत्वं नास्ति खलु इति वक्तुं न शक्यते। एवम् अर्थकल्पने तु तत्र पदान्तत्वम् अस्ति एव, अतः तत्र दकारः भवेदेव। अवगतम्? तद्बीजन्तु असर्वनामस्थाने यचि इति छित्त्वा यजादौ सर्वनामस्थाने पदं नेति व्याख्यानम्। असर्वनामस्थाने इति छित्त्वा योगविभागं कृत्वा यचिभम् इत्यतः यचि इति अनुवर्त्य कथमर्थः कल्पितः? यजादौ सर्वनामस्थाने पदं न। सर्वनामस्थाने परे पदसंज्ञा न भवति असर्वनामस्थाने। कुत्र तत्? यजादौ एव। इतरत्र तु भवेत् इति अर्थः आयाति। एवं च सुपरेपि पूर्वस्य पदसंज्ञा भवति, दकारोऽपि सुलभः एव। अवगतम्? चैवं राजा इत्यादौ न लोपे कृते सोरुत्व विसर्गौ स्याताम् इति वाच्यम्। शब्दरत्नं किञ्चित् अस्ति मध्ये। उत्तमपि इति तस्यैव प्रसङ्गः किञ्चित् स्पष्टं भवति। मूलस्यैव प्रसङ्गः अस्ति। उत्वम् इति अपि न पूर्वरूपं रोरुत्वे इति।
तत्र अभिनो अत्र इत्यत्र उत्वं न स्यात् इति खलु उक्तं संयोगान्तस्य लोपस्य यदि असिद्धत्वं तर्हि उत्वं न स्यात् इति उक्तं खलु तत्पक्षम् आश्रित्य वदति उत्वमपि इति अपि न पूर्वयोः अर्थात् उत्तमपि भवति पूर्वरूपमपि भवति पूर्व अभिनो इत्यत्र अभिनो अत्र इत्यत्र उत्तमं तु भवत्येव पूर्वरूपमपि भवति एवं च अभिनो अत्र इति जायते रोरुत्वे सिद्धकाण्डे संयोगान्तलोपः रो उत्वे इति सिद्धपाठ इति पाठे रोः उत्तममपि भवति पूर्वरूपमपि भवति रोरुत्वे इति हम्म। कर्तव्ये कृते चेति शेषः नमुने इतिवत् नमुने इतिवत् कथम् इति चेत् नमुने इति इत्यत्र यथा नाकर्तव्ये आङ्गोनास्त्र्याम् इत्यनेन नाकर्तव्ये यथा मुत्वं सिद्धमेव अन्यथा यदि मुत्वं सिद्धं न स्यात् तर्हि नाभावं कर्तुं न शक्यते स्म कथं मु इत्यत्र उकारः अस्ति इति कृत्वा खलु तत्र घिसंज्ञ उकारः अस्ति इति कृत्वा नाभावः क्रियते यदि अदसो सेर्तादुदोम इत्यनेन मुत्वम् असिद्धम् इत्यनेन विधीयमानं मुत्वम् असिद्धं स्यात् तर्हि तत्र न दृश्यते तेन नाभावः कर्तुं न शक्यते एवं च नाभावे कर्तव्ये मुत्वं सिद्धं भवति इति यथा तत्र उक्तं तत्र अत्रापि उत्वे कर्तव्येपि संयोगान्तलोपः सिद्धः भवति इति उच्यते हरिव इति हरिवो मेदिनं त्व इत्यत्र यथा सिद्धं संयोगान्तलोपः यथा सिद्धः तथैव अत्रापि हरिशब्दान् मतुपि छन्दसीरः इति वक्त्वे प्रक्रियां वदति हरिवो इत्यत्र प्रक्रिया का इति वदति हरिशब्दान् मतुपि हरिशब्दात् मतु प्रत्ययकृते छन्दसीरः इति वक्त्वे नुमि संयोगान्तलोपे मतुवसो इति रुत्वे उत्वे गुणः प्रक्रिया तु अस्माभिः अवगता एव क्लेशः अस्ति कस्यापि प्रक्रियायाम् अस्तु अग्रे गच्छामः कः चेदादिति हम्म कीर्तयतेः कुविच कुविचावेव कुविच आवेव न कुविचो एव कुविचावेव न स्तः वृत्तेर् यङ्लुकि लङ्गि इडाभावे तिप् चिपोः प्रयोगे एव नास्ति प्रयोग एव नास्ति अस्तु इदानीं यदि तर्हि छेदादिति कस्य संकेतः रात्सस्य इति सस्य इति छेदात् इति उक्तं खलु ननु यदि तथा छेदः क्रियते सस्य इदानीं दोषः भवदुक्तरीत्या अत्रापि दोषः प्रकल्प्यते सस्य यदि सस्य इति छेदं कुर्मः तर्हि रेफात् परस्य तस्य सस्य लोपः भवति इति यदा उच्येत तदानीं कीर्तधातोः क्विप् प्रत्यये कृते सर्वापहारी क्विप् एवं च कीर्ति इति अस्ति खलु एवं च रेफात् परं तकारः तत्र अस्ति खलु तर्हि तत्रापि तकारलोपापत्तिः खलु भवति वा न वा यदि रेफात् परस्य तस्य सस्यैव लोपः इति एवं नियमः तर्हि कीर्ति इत्यत्र रेफात् परः तकारः लभ्यते वा न वा लभ्यते यदि लभ्यते तर्हि तत्र तकारलोपापत्तिः खलु इति चेत् कीर्तयतेः क्विविचो एव नस्तः वस्तुतः कीर्तधातोः क्विप् प्रत्ययः न भवति अनभिधानात् तादृशप्रयोगस्य अनभिधानात् तथा तादृशं प्रयोगमाश्रित्य अत्र तलोपः प्राप्नोति इति वक्तुं न शक्यते ननु अन्यत्र वृतधातोः यङ्लुकि लङ्लकारे वृतधातोः यङ्लुकि लङ्लकारे अवर्त् इडाभावः अस्ति एवं च तदानीं तिप् प्रत्ययो वा प्रथमपुरुष एकवचनं वा मध्यमपुरुष एकवचनं वा एवं च तत्र यदा गुणः भवति अवर्त अथवा अवर्त स इदानीं रेफात् परं तकारः लभ्यते खलु रेफात् परं तकारः लभ्यते खलु तत्रापि लोपापत्तिः खलु इति चेत् वृत्तेर्यङ्लुकि लङि इडभावे तिप्सिपोः प्रयोग एव नास्ति
एवं च एवं यदि कल्प्यते यत् वृतधातोः यङ्लुकि लङ्लकारे इड अभावपक्षे गुणे च यदा रेफात् परं तकारः एवं च तकारस्य लोपः स्यात् एवं सस्य इति चेत् कृते इति चेत् वृतधातोः यङ्लुकि एवं तिप्सितोः प्रयोग एव नास्ति अतः तत्रापि तलोपप्रसङ्गः नास्ति इति वदति वृत्तेर्यङ्लुकि लङि इडभावे तिप्सितोः प्रयोग एव नास्ति यथा लक्षणम् अप्रयुक्तेः यथा अलक्षणम् अप्रयुक्ते अप्रयुक्त शब्दे लक्षण प्रवृत्तिः न भवति ये प्रयोगाः लोके न दृश्यन्ते तत्तादृश विषये लक्षण प्रवृत्ति अपि न भवति यतो हि व्याकरणं नाम प्रयुक्तानां खलु अन्वाख्यानं वाङ्मये ये शब्दाः प्रयुक्ताः तेषां खलु अन्वाख्यानं करोति न हि व्याकरणेन नूतनाः शब्दाः निष्पाद्यन्ते पश्पशायां भवन्तः पठितवन्तः स्युः नित्यः शब्दः इति प्रसङ्गे लौकिकम् उदाहरणं वदता भाष्यकारिणा उच्यते न हि घटेन कार्यं करिष्यन् कश्चित् कुम्भकारकुलं गत्वा कुरु घटं कार्यम् अनेन करिष्यामि न तथा कश्चित् वैयाकरणकुलं गत्वा कुरु शब्दान् प्रयुक्षे इति व्याकरणेन तावत् नूतनाः शब्दाः न निष्पाद्यन्ते कथञ्चित् प्रक्रियां सूत्राणि संयुज्य नूतनाः शब्दाः न निष्पाद्यन्ते अपि तु वाङ्मये प्रयुक्तानां पदानामेव अन्वाख्यानं व्याकरणेन क्रियते अतः वाङ्मये लोके येषां पदानां व्यवहारो दृश्यते तत् तादृशानां पदानामेव अन्वाख्यानं व्याकरणेन क्रियते अतः वृतधातोः यङ्लुकि लङि तिपि सिपि वा रेफात् परं तकारः लभ्यते अतः तत्र तलोपः प्रसङ्गः अथवा कीर्तधातोः कुपि कृते रेफात् परं तकारः लभ्यते तत्र तलोपः प्रसङ्गः इति तु न वक्तव्यम् तादृशप्रयोगस्य अनविधानात् तादृशप्रयोग एव नास्ति अतः अप्रयुक्तानाम् अलक्षणं यत्र अप्रयुक्ताः शब्दाः तत्र लक्षणं न प्रवर्तते यथा लक्षणम् अप्रयुक्ते इत्यत्रैव भाष्योक्तेः अप्रयुक्ते लक्षणप्रवृत्तिभावस्यैव योग्यता इत्यर्थः अप्रयुक्तानां पदानां विषये लक्षणप्रवृत्तिः न भवति प्रयुक्तानाम् इदमन्वाख्यानम् इति सिद्धान्तः अयमेव सिद्धान्तः भाष्यकाराणां यत् प्रयुक्तानामेव अन्वाख्यानं व्याकरणेन क्रियते न तावता लक्षणपुरस्सरं नूतनाः शब्दाः निष्पाद्यन्ते इति तथा न प्रयुक्तानाम् इदम् अन्वाख्यानमिति सिद्धान्तात् नेति व्याख्यानमिति उपपादितं चेदं रामशब्दान्ते नेति इति व्याख्यानमिति किमिति चेत् तत्र पदसंज्ञा विषये तद्वदति सुपरेपि पूर्वस्य पदसंज्ञा भवति एवं च उखास्रस् इत्यादौ अपि पदत्वम् अस्ति दकारः भवति इति मूले किम् उक्तं तत्र पश्यन्तु नेति तस्य लिङ्गं तद्बीजन्तु असर्वनामस्थाने यचि इति छित्त्वा यजादौ सर्वनामस्थाने पदं नेति व्याख्यानम् तथा अर्थः यदा कल्प्यते असर्वनामस्थाने इति छित्त्वा यचिभम् इत्यतः यचि इति अनुवर्त्य तथा यदा अर्थः प्रकल्प्यते सर्वनामस्थाने परे यदि पदसंज्ञा न भवति तर्हि यजादौ एव एवं च सु इत्यत्र यजादित्वं नास्ति इत्यतः पदसंज्ञा भवति इति न इति यदुक्तं तदेव लिङ्गमाश्रित्य अत्र वदति किमिति नेति व्याख्यानम् इति अर्थात् तथा अर्थकल्पनं क्रियते चेत् सुविभक्तौ तु पदसंज्ञा भवत्येव उपपादितं च इदं रामशब्दान्ते अस्माभिः अस्मिन् विषये विचारः कृतः एव यत् सुविभक्ति परेपि पूर्वस्य पदसंज्ञा भवति न चैवं राजा इत्यादौ न लोपे कृते स्ववृत्तविसर्गौ स्याताम् इति वाच्यम् न चैवं राजा इत्यादौ न लोपे कृते सोः ऋत्वविसर्गो स्याताम् इति वाच्यम् इदानीं तर्हि सुपरे
पूर्वस्यापि पदत्वं सम्पादितं भवति। सुविभक्तौ परे प्रकृतेः पदत्वं सम्पादितं। तर्हि इदानीं राजाशब्दनिष्पादनवेलायां राजसु इति दशायां सर्वनामस्थाने च सम्बुद्धौ इति दीर्घे कृते राजान् स इत्यवस्थायां किं जायते? पूर्वस्य पदसंज्ञा जायते। सौ परेपि पूर्वस्य पदसंज्ञा जायते। यदि पदसंज्ञा जायते तदानीं नान्तं पदं लभ्यते। तत्र राजान् स इत्यवस्थायामपि सुलोपे कृते तु नान्तं पदं लभ्यते इति सुलभं, तत्र क्लेशः एव नास्ति। परन्तु इदानीं किमुक्तं भवद्भिः? सौ परेपि पूर्वस्य पदत्वम् अस्ति, पूर्वस्य पदत्वम् अस्ति। एवं च राजान् स इत्यवस्थायामपि पूर्वस्य पदत्वम् अस्ति इति कृत्वा न लोप आदावेव प्रवर्तते। पदत्वं तु अस्ति खलु। पूर्वं किं क्रियते स्म? सलोपं कृत्वा राजान् इति पदान्तत्वं सम्पाद्यते, तदानीं न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः क्रियते। इदानीं सुपरेपि पूर्वस्य यदि पदसंज्ञा यदि उच्येत तदानीं राजान् स इत्यवस्थायां नान्तं पदं लभ्यते इति कृत्वा न लोपः प्रातिपदिकान्तस्य इत्यनेन सुस्थितेपि पूर्वस्य नकारस्य किं भवति? लोपः भवति। यदि लोपः भवति इदानीं सुलोपः न सम्भवति, संयोगान्तं नास्ति। इदानीं यदि संयोगान्तं नास्ति सुलोपो न भवति। यदि सुलोपो न भवति तर्हि तस्य ऋत्वे विसर्गे राजाः इति अनिष्टं रूपं स्यात्। अवगच्छति? तदेव इदानीं प्रतिपादितं खलु। सर्वनामस्थाने यचि इति योगविभागेन सुपरेपि पूर्वस्य पदसंज्ञा, अतः खलु दत्वम् उखास्रदित्यत्र दत्वं प्रतिपाद्यते। एवं च यदि सुपरेपि पूर्वस्य पदसंज्ञा तर्हि राजान् स इत्यवस्थायां सुस्थितेपि पूर्वस्य पदसंज्ञायां सत्यां न लोपः प्रातिपदिकान्तस्य इत्यनेन लोपे कृते संयोगान्ताभावात् इदानीं स्वस्य ऋत्वे विसर्गे राजाः इति असिद्धम् अनिष्टं रूपं स्यात् खलु। न चैवं राजा इत्यादौ न लोपे कृते सो ऋत्वविसर्गो स्याताम् इति वाच्यम्। इति न इत्यनेन सम्बन्धः इति न च वाच्यम् इति तथा न वक्तव्यम्, तथा न भवति। कथम् इति चेत् किञ्चित् मूलम् इतोत् इति सिद्धे पथिमथि इत्याकार विधानेन प्रथमं सुलोपस्य ज्ञापनात्। एवं पठनेन सौलभ्यं जायते वा आदौ मूलं मूलं पठित्वा गच्छामः? येन सङ्गतिः ज्ञायते इति न्यूनातिन्यूनम् एतत् सूत्रं भवतु, यतो एतत् बहु दीर्घं सूत्रम्। आदौ मूलं समाप्य पुनः यदि पश्चात् शब्दरत्नं प्रति आगच्छामः चेत् सङ्गतिः न ज्ञायेत। न्यूनातिन्यूनम् एतत् सूत्रम्, अन्यत् तु लघु लघु सूत्रं, चिन्ता नास्ति। तर्हि इदानीं किं जातं? तर्हि पूर्वस्य पदसंज्ञायां सत्यां न लोपे कृते सो ऋत्वे विसर्गे इदानीं किं स्यात्? राजाः इति अनिष्टं रूपं स्यात् इति चेत् इति न वक्तव्यं। कथम् इति चेत् इतोऽत् इति सिद्धे पथिमति इत्याकारविधानेन प्रथमं सुलोपस्य ज्ञापनात्। तथा न भवति भो। आदौ सुलोप एव भवति, ततः परं नकारलोपः भवति। आदौ नकारं लोपं कृत्वा संयोगान्तं नास्ति, अतः ऋत्वविसर्गं कृत्वा राजाः इति अनिष्टं रूपम् इति तथा क्लिष्टकल्पनं मास्तु। कथम् इति चेत् तत्र ज्ञापनं प्रदर्शयति, आदौ सुलोप एव भवति इत्यस्य ज्ञापनं प्रदर्शयति। इतोऽत् इति सिद्धे पन्थाः इति रूपं यदा साधयामः, पथिन् शब्दात् सु इदानीं किमुच्यते? नकारस्य पथिन् इत्यत्र पथिमति इत्यनेन इकारस्य स्थाने अत्वं विद्यते। एवं च पथन् इति जायते खलु। प्रक्रिया कथमस्ति अत्र? पन्थाः इति रूपसाधनं को वा करोति वा? तेन तत्तु इतोऽत् सर्वनामस्थाने अन्यथा इतोऽत् सर्वनामस्थाने इत्यनेन पथि इत्यत्र इकारस्य स्थाने अकारः विद्यते। एवं च पथन् इति जायते। ततः परं किमुच्यते? पथिमति इति सूत्रेण नकारस्य आत्वं विधीयते। आकारे कृते
थोन्थः इत्यनेन न्थादेशे कृते पन्था सोः ऋत्वे विसर्गे च पन्थाः इति रूपं साध्यते। इदानीं वस्तुतः अत्र नत्वं नकारस्य स्थाने आकारविधानं मास्तु, तद् विनापि पन्था इति रूपं सिद्ध्यति। कथम् इति चेत् पथि इतोत् सर्वनामस्थाने इत्यनेन अत्वे कृते पठन् इति जाते, पठन् इति जाते थोन्तः इत्यनेन थकारस्य न्थ इति आदेशः। एवञ्च पन्थन् किं जातं? पन्थन् इति जातं। पन्थन् इति जाते नान्तमस्ति, अतः सर्वनामस्थाने च असम्बुद्धो इत्यनेन उपधा दीर्घे पन्थान् इति जायते, पन्थान् जायते। इदानीं सु अस्ति इति कृत्वा पूर्वस्य पदसंज्ञा अस्ति इति नलोपः क्रियते, पन्था प्लस् सु, इदानीं सोः ऋत्वे पन्थाः इति रूपं जायते खलु। तर्हि इदानीं पथिमति सूत्रेण आकारविधानस्य अपेक्षा आगता वा? पन्थाः इति रूपसाधयितुं किं सूत्रम् आगतं? पथिमति इति सूत्रम् आगतं। तेन नकारस्य स्थाने आकारः विधीयते। वस्तुतः आकार विधानं विनापि इदानीम् इतोत् सर्वनामस्थाने इत्यनेन अत्वे कृते पुनः थोन्थः इत्यनेन न्थादेशे पन्थान् इति जाते पूर्वस्य पदसंज्ञायां सत्यां नकारे पूर्वं सर्वनामस्थाने च असम्बुद्धो इत्यनेन उपधा दीर्घे नकारस्य नलोपः प्रातिपदिकान्तस्य इति नलोपे कृते सोऽऋत्वे विसर्गे च पन्थाः इति रूपं जायत एव। तदर्थं पथिमति इति सूत्रेण नकारस्य स्थाने आकारविधानं नापेक्षते, परन्तु आकारविधानं कृतं पाणिनिना। तेन ज्ञायते किमर्थं कृतं नाम, यदि इदानीं भवद्भिः किम् उच्यते, यदि पथिन्सु इत्यवस्थायां पथिन्स इत्यवस्थायां सुविभक्तिदृष्ट्या पूर्वस्य पदसंज्ञायां सत्याम् इदानीं किं स्यात्? तर्हि इदानीं पथिन् प्लस् स इत्यवस्थायां यदि नकारस्य स्थाने आकारः न विधीयेत, नकारस्य स्थाने आकारः न विधीयेत, तर्हि न स इत्यनयोः संयोगः अस्ति न वा? संयोगः अस्ति इति कृत्वा किं स्यात्? संयोगान्तस्य लोपः इत्यनेन सलोपः, विभक्तिसम्बन्धीयः सलोपः, सलोपः स तस्य लोपः स्यात्। एवञ्च पन्थाः इति वक्तुम् इति रूपं साधयितुं न शक्यते स्म। तदर्थं किं कृतम्? आदौ नकारस्य स्थाने आत्वं विहितम्। आत्वं विहितं तेन किं भवति? इदानीं संयोगान्तस्य लोपः न भवति। अन्यथा पूर्वोक्तरीत्या यदि इतोत् सर्वनामस्थाने इत्यनेन अत्वे कृते न्थादेशे सर्वनामस्थाने च असम्बुद्धो इत्यनेन उपधा दीर्घे नलोपे च कृते पन्था इति यदि रूपं साधयितुं शक्यते स्म, तर्हि आकारविधानं व्यर्थं सत् प्रतिपादयति यत् आदौ सुलोपः स्यात्। तत्र यदि आकारः नास्ति, आकारविधानं नास्ति चेत् किं स्यात्? नकारात् परं सु अस्ति इति कृत्वा सुलोपः स्यात्, तन्माभूत् इत्येतदर्थम् आकारविधानम्। अतः एतत् आकारविधानं किं ज्ञापयति? नलोपात् प्रागेव सुलोपो भवति इति। इदानीं पूर्वं राजा इत्यत्र कथम् आक्षेपः कृतः? सोः लोपात् पूर्वं नकारस्य लोपे कृते सोः ऋत्वे विसर्गे च राजाः इति अरिष्टं रूपं स्यात् इति उक्तं। वस्तुतः अनेन ज्ञापनेन यद्यपि पूर्वस्य पदसंज्ञा अस्ति तथापि नलोपात् पूर्वमेव सुलोपो भवति इति अनेन ज्ञापनेन, अनेन आकारविधानेन ज्ञाप्यते। पथिमति इति आकारविधानेन एतद् ज्ञाप्यते यत् यद्यपि पदत्वम् अस्ति, सुपरे पूर्वस्य यद्यपि पदत्वम् अस्ति, तथापि नकारात् प्रागेव सुलोपः प्राप्नोति, तन्माभूत् इत्येतदर्थम् आकारविधानं चरितार्थम्। अतः आकारविधानेन नलोपात् प्रागेव सुलोपो भवति इति ज्ञाप्यते। अवगतं सर्वैः? न चैवं राजा इत्यादौ नलोपे कृते सोः ऋत्वविसर्गौ स्याताम् इति वाच्यं, तथा न वाच्यं। किमर्थम् इत्युक्ते
इतो इति सिद्धे पथिमति इत्याकार विधानेन प्रथमं सुलोपस्य ज्ञापनात् यत् एवं कस्य परन्तु इदानीं तदपेक्षया पूर्वस्य पदसंज्ञायां सत्यां नलोपस्य प्रसंग एव अस्ति खलु हाँ न तथा कथं वक्तुं परत्वात् नाम हाँ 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 एवं तद् ज्ञापितं सम्बुद्धिग्रहणेन न तत्तु ज्ञापनेन सिद्धः इति ज्ञाप्यते सिद्धत्वम् अस्ति तथापि तत्तु तेन बाध्यते हाँ एवं एवं परत्रिपादि परत्रिपादि असिद्धं भवति खलु असिद्धं परन्तु अस्मिन् कल्पे तथा वक्तुं न शक्यते अस्मिन् कल्पे तथा वक्तुं न शक्यते सिद्धः इति यद्यपि ज्ञाप्यते तथापि अस्मिन् कल्पे तथा वक्तुं न शक्यते यतो हि पदत्वं भवति चेत् साक्षात् नलोपः प्रातिपदिकान्तस्य इत्यस्य उपस्थितिः भवत्येव उपस्थितिः अस्ति अतः सिद्धत्वात् आदौ तदेव भवतु इति तथा एवं कृते अकृतेपि न लोपः कर्तव्यः कृते अकृतेपि न लोपः कर्तव्यः इत्यपि वक्तुं शक्यते सत्यम् एवं च इदानीं किम् आगतं तर्हि पदसंज्ञा सुपरे पूर्वस्य यदि पदसंज्ञा सुपरे यदि पूर्वस्य पदसंज्ञा तर्हि नलोपः प्राप्यते राजा इत्यादौ इति चेत् नलोपो न पूर्वं नलोपः भवति परं सुलोपः भवति इति वक्तुं न शक्यते पथिमति इति सूत्रेण आकारविधानेन एतद् ज्ञाप्यते एव यद् आदौ सुलोपो भवति ततः परमेव नलोपः भवति इति एतावता ज्ञापनेन आगतम् ननु नैतज्ञः कोऽपि पठति नु नैतज्ज्ञापकं सम्बुद्धौ चरितार्थत्वात् हे पन्थाः मन्थाः ऋभुक्षाः तत्र हि दीर्घः अयं पक्षः इदानीम् अग्रे पुनः खण्ड्यते अयं पक्षः अग्रे खण्ड्यते एवं कल्पयितुं न शक्यते इति अग्रे खण्ड्यते ज्ञापकं भवितुं नार्हति इति अग्रे वदति दोषस्तु तं लक्ष्यीकृत्य कदाचित् एवं कल्पना क्रियते इतरत्र तस्य अतिव्याप्तिः अपि भवति कुत्रचित् अव्याप्तिरपि भवति वस्तुगत्या इदानीं तल्लक्ष्यम् आश्रित्य एवं न्यासान्तरकल्पनं वा अथवा छेद वा इति एवं कल्पना क्रियते तावता अन्यत्र तस्य अतिव्याप्तिस्तु कदाचित् भवति अव्याप्तिस्तु कदाचित् भवति अतः सपक्षः न परन्तु एवमपि भवितुम् अर्हति वा इति कश्चन पक्षः उत्थाप्यते स पक्षः सिद्धान्तत्वेन उपस्थापितः खलु अस्तु तर्हि इदानीं ननु नैतज्ज्ञापकं सम्बुद्धौ चरितार्थत्वात् इदानीम् एतद् ज्ञापकं भवितुम् अन्नार्हति पथिमति सूत्रेण नकारस्य स्थाने आकारविधानम् एतद् न ज्ञापयितुं शक्नोति यत् नलोपात् पूर्वमेव सुलोपो भवति इति एतद् ज्ञापयितुं न शक्यते कदा ज्ञापयति यदा व्यर्थं भवति व्यर्थीभूय खलु ज्ञापयेत् परन्तु इदं सूत्रं न व्यर्थं पथिमति सूत्रेण आकारविधानं न व्यर्थं व्यर्थीभूय ज्ञापयेत् व्यर्थं न कथम् इति चेत् ननु नैतज्ज्ञापकं सम्बुद्धौ चरितार्थत्वात् यतोहि सम्बुद्धौ सर्वनामस्थाने च असम्बुद्धौ असम्बुद्धौ इति उक्तत्वात् उपधादीर्घं कर्तुं न शक्यते पन्थाः सम्बोधने यदा
असम्बुद्धो इति निषेधात् पर्युदासत्वात् तत्र तेन दीर्घं कर्तुं न शक्यते। अथवा नलोपोपि तत्र निषिद्धः, नङि सम्बुद्धो इति नलोपोपि निषिद्धः। तत्र भवद्भिः पन्था इति अन्यथा साधितमासीत्। कथं साधितमासीत्? आकारविधानस्य अनावश्यकतां प्रतिपादयितुं पन्था इति रूपं कथं साधितमासीत्? आदौ पथिन् शब्दात् इतोत्सर्वनामस्थाने अत्वे कृते थोन्तः इत्यनेन थादेशे इदानीं सर्वनामस्थाने च सम्बुद्धो इति उपधा दीर्घे नलोपः आदौ नलोपे कृते सोरुत्वे विसर्गे च पन्था इति सिद्ध्यति। अतः पथिमति इति सूत्रेण नकारस्य स्थाने आकारविधानं मास्तु। व्यर्थं व्यर्थं स ज्ञापयति नास्ति। सुलोपो आदौ भवति, नलोपः परं भवति इति तथा ज्ञापितं भवति। वस्तुतः एतत् सूत्रं न व्यर्थं। किमर्थमिति चेत् संबोधने अस्य आवश्यकता वर्तते। संबोधने सर्वनामस्थाने च असम्बुद्धो इत्यनेन दीर्घं कर्तुं न शक्यते। नकारलोपोऽपि वारितः तत्र नङि सम्बुद्धो इत्यनेन नकारलोपोऽपि वारितः। तस्मात् अनेन सूत्रेण एव नकारस्य स्थाने आकारं विधाय पन्थाः इति रूपसाधनीयं। कुत्र? संबोधने। अतः संबोधने अस्य सूत्रस्य चारितार्थ्यात् तथा ज्ञापयितुं चारितार्थ्यम् अस्ति इति कृत्वा ज्ञापयितुं न शक्यते यत् आदौ सुलोपो भवति ततः परं नकारलोपो भवति इति तथा ज्ञापयितुं न शक्यते। ज्ञापनं तु व्यर्थीभूय ज्ञापनं भवति। एतत्तु अन्यत्र चरितार्थम् इति कृत्वा ज्ञापयितुं न शक्यते। अवगतम्? हे पन्थाः, हे मन्थाः, रुभुक्षाः, तत्र हि दीर्घः असम्बुद्धो इति पर्युदस्तः। तदेव वदति। दीर्घ सर्वनामस्थाने च असम्बुद्धो इति असम्बुद्धो इति पर्युदासः कृतः। अतः सम्बुद्धौ दीर्घः तेन भवितुं नार्हति। अतः आकार विधातुं पथिमति इति सूत्रम् अपेक्षते एव। तदेव वदति असम्बुद्धो इति पर्युदस्तः। नलोपश्च निषिद्धः। नलोपोऽपि तत्र निषिद्धः एव। यदि नलोपं कर्तुं गच्छन्ति भवन्तः, संबोधने नङि सम्बुद्धो इति नलोपः निषिद्धः एव। तन्नलोपमपि कर्तुं न शक्यते। तस्मात् तत्र नकारस्य स्थाने आकारविधानम् अवश्यम् आवश्यकमेव। तदर्थं पथिमति इति सूत्रं चरितार्थं। चारितार्थ्यात् तद् ज्ञापयितुं न शक्नोति यत् आदौ सुलोपो भवति परं नकारलोपो भवति इति तथा वक्तुं न शक्यते। एवं तर्हि न लोपात् प्राक् संयोगान्त लोप इत्यर्थे नङि सम्बुद्ध्योः इति सूत्रमेव ज्ञापकमस्तु। तर्हि एतन्न ज्ञापकम्। इदानीं पथिमति इति सूत्रेण आकारविधानं न ज्ञापकं भवति यत् आदौ सुलोपो भवति परं न लोपो भवति इति तस्य ज्ञापकम् इदानीम् एतत् सूत्रं नास्ति। तर्हि नङि सम्बुद्धो इति सूत्रमेव ज्ञापकमस्तु। नङि सम्बुद्धो इति सूत्रमेव ज्ञापकमस्तु। कस्य ज्ञापकम्? आदौ सुलोपो भवेत् तदनन्तरं न लोपो भवेत् इत्यस्य ज्ञापकं किं भवति? नो चेत् सम्बुद्धिग्रहणस्य यदि न लोपः आदौ क्रियते तर्हि नान्तं पदं न लभ्यते खलु। तर्हि यदि नान्तं पदं न लभ्यते तर्हि नङि सम्बुद्धो इत्यनेन कस्य निषेधः कर्तव्यः? न लोपस्य पूर्वं यदि नकारस्य पदसंज्ञायां सत्यां यदि आदौ न लोपः स्यात् तर्हि न लोपो मा भूत् इत्यर्थं सम्बुद्धिग्रहणं व्यर्थं खलु। व्यर्थं सत् एतद् ज्ञापयति यद् आदौ सुलोपो भवेत्। यदि षष्ट्यन्तपक्षः अग्रे इतोपि किञ्चित् स्पष्टं भवति। षष्ट्यन्तत नङि सम्बुद्ध्योः इत्यस्य षष्ठ्यन्तपक्षः अङ्गीक्रियते चेत् सैव पक्षः अग्रे अङ्गीक्रियत एव। तर्हि कः अर्थः स्यात्? पूर्वमपि अयं विचारः आगतः आसीत् ह्यः। षष्ठी नङि सम्बुद्ध्यो तत्र ङिसम्बुद्ध्यो इति सप्तमी वा षष्ठी वा इति। यदि सप्तमी चेत् परे यदि ङीसु नास्ति चेत् तद् व्यर्थं भवति। षष्ट्यन्तत्वपक्षे किं स्यात् इदानीं? यन्तं सम्बुद्ध्यन्तं यत् सम्बुद्ध्यन्तं यः नकारः तस्य निषेधः तेन क्रियते। इदानीं यन्तत्वं सम्बुद्ध्यन्तत्वं कदा आगच्छति? सुलोपे कृते खलु यन्तत्वं सम्बुद्ध्यन्तत्वम् आगच्छति। अतः नङि सम्बुद्ध्यो एव आदौ सुलोपं कारयति। सुलोपे कृते तस्य यन्तत्वं
सम्बुध्यन्तत्वम् आगच्छति तत्र सम्बुध्यन्ते विद्यमानः यः नकारः तस्य लोपो मा भूत् इत्येतदर्थम् इदं सूत्रम् चरितार्थं भवति। अतः इदानीम् इदं सूत्रमेव ज्ञापयति यद् नङि सम्बुद्ध्यो इति सूत्रमेव ज्ञापयति यत् न लोपात् प्रागेव सुलोपो भवति। सुलोपे कृते एव ण्यन्तत्वं सम्बुध्यन्तत्वं वक्तुं शक्यते। तस्मात् नङि सम्बुद्ध्यो इति सूत्रमेव ज्ञापकम्। तर्हि नङि सम्बुद्ध्यो इति सूत्रम् इदानीं ज्ञापकद्वयं ज्ञापयति। किं किं ज्ञापयति? पूर्वं किं ज्ञापितं तेन? सम्बुद्धिग्रहणेन किं ज्ञापितमासीत्? संयोगान्तलोपः नासिद्धः, सिद्धः इत्यर्थः। संयोगान्तलोपः सिद्धः। इदानीं किं ज्ञापयति? न लोपात् प्राक् सुलोपो भवति इति ज्ञापनद्वयं तेन विधीयते। अस्तु। एवं तर्हि न लोपात् प्राक् संयोगान्तलोप इत्यर्थे नङि सम्बुद्ध्यो इति सूत्रमेव ज्ञापकम् अस्तु। तथा हि कथमिति मूले एव वदति। को वा पठति वा मूलं? तथा हि गीसम्बुद्ध्योः इति षष्ठी न तु सप्तमी गेहि लुकालुप्ततया प्रत्ययलक्षणाभावात् यन्त्यस्य च प्रातिपदिकस्येति सामानाधिकरण्येन अन्वयः न च प्रथमं संयोगान्तलोपं विना सम्बुध्यन्तं प्रातिपदिकं लभ्यते। एवम् इदानीम् अस्माभिः चर्चा कृता एव। तथा हि ङिसम्बुद्ध्यो इति षष्ठी न तु सप्तमी। वस्तुतः ङिसम्बुद्ध्यो इति पक्षद्वयं पूर्वम् आगतं। किं षष्ठी वा सप्तमी वा इति। सप्तमी पक्षेपि तत्र दोषः आगतः निवारितः, षष्ठी पक्षेपि आगतः निवारितः। वस्तुतः षष्ठी ण्यन्तं सम्बुध्यन्तं ण्यन्तस्य सम्बुध्यन्तस्य नकारस्य लोपो न भवति इति षष्ट्यन्तपक्षे एव आश्रीयते। कथं किमर्थम् इति चेत् तथा हि ङिसम्बुद्ध्यो इति षष्ठी न तु सप्तमी। ङेर् लुका लुप्ततया प्रत्ययलक्षणाभावात् ङन्तस्य च प्रातिपदिकस्य इति सामानाधिकरण्येन अन्वयः। यतोहि यदि सप्तमी पक्षः अङ्गीक्रियते तर्हि किं स्यात्? ङौ परे सम्बुद्धि परे न लोपो न स्यात् इति अर्थः स्यात्। वस्तुतः ङि इत्यस्य लुक् विधीयते। सुपां सुलुक्कसवर्णक्षया डाट्यया जालः वैदिक प्रयोगेषु ङेः लुक् विधीयते। यदि ङेः लुक् विधीयते तत्र न लोपवारयितुम् इदं सूत्रं कार्याय नागच्छति। यतोहि लुक् विधीयते इति कृत्वा प्रत्ययलक्षणेन आनेतुं न शक्यते। यदि प्रत्ययलक्षणेन आनेतुं न शक्यते तर्हि ङि परे नकारस्य लोपो न भवति इति नङि सम्बुद्ध्यो इति नकारनिषेधं कर्तुं न शक्नुयात्। यदि सप्तमी पक्षः चेत् अर्थः कथं स्यात्? ङि परे स्यात्, सम्बुद्धि परे च स्यात्। लुकि पुनः ङेः आनयनं तु न सम्भवति। किमर्थं? प्रत्ययलोपे प्रत्ययलक्षणमिति आनयनं तु न सम्भवति। किमर्थं? लुकालुप्तत्वात् नलुमताङ्गस्य इत्यनेन निषेधः। पुनः इयं वदति सपक्षः इत्युक्ते अनित्यः खलु नलुमताङ्गस्य इति आगच्छति, सोऽपि पक्षः आगच्छति। इदानीम् एतावता किं जातं? यदि सप्तमी पक्षः अङ्गीक्रियेत तदा ङेः आनयनं न सम्भवति। यतोहि ङेः लुक् कृते लुकालुप्तत्वात् प्रत्ययलक्षणेन तस्य आनयनं न सम्भवति। अतः ङेः अभावे नकारस्य न लोपो न भवति इति वक्तुं न शक्नोति। अतः षष्ट्यन्तपक्षः अङ्गीकर्तव्यः। षष्ट्यन्तपक्षः यदि अङ्गीक्रियेत तदानीम् अर्थः कथं स्यात्? ङन्तस्य सम्बुध्यन्तस्य प्रातिपदिकस्य इति अधिकारलब्धत्वात् एवं च ङन्तस्य सम्बुध्यन्तस्य प्रातिपदिकस्य नकारस्य लोपो न भवति इति अर्थम् एवं कल्पयितुं षष्ट्यन्तपक्षे शक्यते। सप्तमी पक्षे तु तथा अर्थकल्पने ङन्तस्य अभावात् निषेधः कर्तुं न शक्यते। अतः षष्ट्यन्तपक्षः एव ज्यायान्। तथा हि ङिसम्बुद्ध्योः इति षष्ठी न तु सप्तमी। ङेर्लुकालुप्ततया प्रत्ययलक्षणाभावात् आनयनं न सम्भवति इति कृत्वा षष्ट्यन्तपक्षः एव अङ्गीकर्तव्यः। ङन्तस्य च प्रातिपदिकस्य सामानाधिकरण्ये अन्वयः। एवं च प्रातिपदिकस्य इति अधिकारलब्धस्य प्रातिपदिकस्य इत्यनेन सह सामानाधिकरण्यमपि भवति। एवं च ङन्तस्य
सम्बुध्यन्तस्य प्रातिपदिकस्य यः नकारः तस्य नकारस्य लोपो न भवति इति निषेधः कर्तुं शक्नोति। अवगम्यते सर्वैः? न च प्रथमं संयोगान्तं लोपमिनां सम्बुध्यन्तं प्रातिपदिकं लभ्यते। आदौ यदि सुलोपो न क्रियते तदानीं सम्बुध्यन्तं तु न लभ्यते। षष्ठीपक्षे इदानीं सम्बुध्यन्तम् अपेक्षते, तस्य खलु नकारस्य निषेधः अनेन सूत्रेण कुर्यात्, अनेन सूत्रेण कर्तुं शक्यते। परन्तु इदानीं यदि सम्बुध्यन्तं कदा भवति? यदा आदौ सुलोपो भवति। अतः इदानीं नगि सम्बुद्ध्यो एव ज्ञापकं यत् आदौ सुलोपो भवति, न लोपात् प्रागेव सुलोपो भवति इति एतत् सूत्रं। पूर्वं पथिमति इति सूत्रं ज्ञापकम् इति उक्तं। प्रसङ्गं सम्पूर्णं क्रमशः अवगच्छन्तु, नो चेत् विषयः इतस्ततः भवति। आदौ किं ज्ञापकम् उक्तं? न लोपात् प्राक् सुलोपो भवति इत्यस्य ज्ञापकं किम् इति उक्तमासीत्? पथिमति इति सूत्रेण नकारस्य स्थाने आकारविधानं ज्ञापकम् इति उक्तमासीत्। वस्तुतः तद् ज्ञापकं भवितुं नार्हति। किमर्थम् इत्युक्ते सम्बुद्धौ तस्य चारितार्थम् अस्ति। सम्बोधने तु तदेव तेनैव सूत्रेण आकारः विधातव्यः एव, अन्यथा साधयितुं न शक्यते। एवं च अचारितार्थं चेत् ज्ञापनीयं, परन्तु यदा चारितार्थ्यम् अन्यत्र अस्ति तदानीं तेन ज्ञापयितुं न शक्यते। तर्हि नगि सम्बुद्धौ इत्येव सूत्रं ज्ञापकं भवतु। कस्य ज्ञापकं? न लोपात् प्राक् सुलोपो भवतु इत्यस्य ज्ञापकं भवतु। अवगम्यते? न च प्रथमं संयोगान्तलोपं विना सम्बुध्यन्तप्रातिपदिकं लभ्यते तस्मात्। तर्हि इदानीं प्रथमहलग्रहणस्य आवश्यकता नास्ति, अनन्तरं तिस्योः इत्यस्यापि आवश्यकता नास्ति, अपृक्तस्य तु आवश्यकता पूर्वमेव नास्ति इति उक्तमासीत्। तर्हि तस्मात् किमुच्यते? तस्मात् ज्ञापः सो इति न्यासे न किञ्चित् बाधकम्। अतः आदौ यद् आरब्धम् अद्य आरम्भदशायामेव आचार्यैः उक्तं यत् एतत् कथं सम्भवति इति। ज्ञापोः सो इत्येव सूत्रं वक्तुम् उचितम् इति यत् मूलकारेण उक्तं, तत्र किमपि बाधकं न। यत्र यत्र बाधकम् आगतं तत्सर्वं बाधकम् एतैः वारितं। तस्मात् ज्ञापोः सो इति न्यासे न किञ्चित् बाधकम्। अतः तदेव सैव न्यासः भवतु, सैव न्यासः भवतु। यदि तु वस्वादिषु दत्त्वम् इति वार्तिकं प्रत्याख्यायते अधातुग्रहणेन, कोऽपि पठति मूलम्, अहं भवताम् अधिकारं न स्वीकर्तुं वाञ्छामि, पठन्तु। यदि तु वस्वादिषु दत्तम् इति वार्तिकं प्रत्याख्यायते अधातुग्रहणेनैव उखास्रद्यादौ दीर्घाभावसिद्धेः, तर्हि हलन् ज्ञापः सोरित्येव सूत्रमस्तु। हल् अपेक्षते, अस्य हृदयं नाङ्गीकरोति, अतः अस्तु हल् इत्यस्य अपेक्षा अस्ति एव। ज्ञापः सो इति सूत्रं वक्तुम् उचितं, तत्र न किमपि बाधकम् इति उक्त्वा अस्तु कथञ्चित् हल् अपि गृह्णीमः। कथम् इति चेत् तत्र वसुस्रंसु इत्यनेन दकारः क्रियते। गन्तव्यं? एवं च वस्वाद् स्कोः संयोगाद्योनन्ते च इति सूत्रदृष्ट्या दत्त्वम् असिद्धम् इति उक्तमासीत्। तत्र पुनः सिद्धकाण्डे वस्वादिषु दत्त्वम् इति वार्तिकं पठितम्। एवं च दत्त्वं सिद्धं भवति, संयोगादिः न लभ्यते इति उक्तमासीत्। वस्तुतः तत् वार्तिकं यदि तस्य वार्तिकस्य यदि प्रत्याख्यानं कुर्मः, कथं प्रत्याख्यानं नाम, वस्तुतः उखास्रस् इत्यवस्थायाम् असन्तः अस्ति इति कृत्वा अत्वसन्तस्य चाधातोः इत्यनेन उपधायाः दीर्घः प्राप्तः, तत्र दीर्घः माभूत् इत्येतदर्थम् इदं वार्तिकम् आरब्धम्। तत्र दीर्घः माभूत् इत्येतदर्थम् इदं वार्तिकम् आरब्धम्। अतः दत्त्वे कृते दत्त्वस्य सिद्धत्वम् अस्ति इति कृत्वा
दत्त्वं यदा क्रियते वसुस्रंसु इत्यनेन दत्त्वं यदा क्रियते तदानीं दत्त्वम् असिद्धं न भवति, अनेन वार्तिकेन सिद्धं भवति। यदि सिद्धं भवति तर्हि असन्तः न लभ्यते, यदि असन्तः न लभ्यते चेत् अत्वसन्तस्य इत्यनेन उपधादीर्घः न भवति। अतः उपधादीर्घः मा भूत् इत्येतदर्थम् इदं वार्तिकम् आरब्धं खलु। यदि दत्त्वम् असिद्धं भवति चेत् अस् इति लभ्यते, उपधादीर्घः भवितुम् अर्हति, प्राप्यते, तन्माभूत् इत्येतदर्थम् इदं वार्तिकम् आरब्धम्। यद् वस्वादिषु दत्त्वं सिद्धं भवति, अतः दत्त्वे सिद्धे कृते असन्तः न लभ्यते, उपधादीर्घोऽपि न भवति इति वक्तुं शक्यते। वस्तुतः इदं वार्तिकं प्रत्याख्यातुं शक्यते। कथं चेत् दीर्घः वारणीयः खलु, असन्तत्वात् दीर्घः प्राप्तः, सदीर्घः मा भूत् इत्येतदर्थम् इदं वार्तिकम् आरम्भणीयम्। परन्तु इदानीम् असन्तत्वम् इदानीं दीर्घस्य वारणम् अन्यथा कर्तुं न शक्यते। कथम् इति चेत् अधातुग्रहणेनैव। कुत्र अधातुग्रहणम्? अत्वसन्तस्य चा धातोः, अधातुः इति अस्ति। एवं च धातुत्वादेव खलु तत्र दीर्घः न भवति। अतः दीर्घवारणार्थं दत्त्वस्य सिद्धं वक्तव्यमिति नास्ति। दीर्घवारणार्थम् इदं वार्तिकम् आरब्धं। तद्वारणाय वार्तिकस्य सिद्धता वक्तुम् अवकाशः नास्ति। यतो हि अधातोः इत्यनेनैव दीर्घः, उपधादीर्घः बाध्यते। एवं च उपधादीर्घः बाध्यते इति कृत्वा इदं वार्तिकं नास्ति। एवं च अनेन प्रकारेण इदं वार्तिकं यदि प्रत्याख्यायते, अनेन प्रकारेण वस्वादिषु दत्त्वं सिद्धम् इति वार्तिकं यदि प्रत्याख्यायते तदानीं दकारस्य नास्ति, दकारस्य सिद्धता नास्ति। यदि नास्ति चेत् उखास्रस् लस्स इत्यवस्थायां सकारादि लभ्यते, सकारादि लभ्यते। यदि लभ्यते तर्हि स्कोस् संयोगात् ज्वलन्ते चैतन्येन आदिसकारस्य लोपः प्राप्तः, तन्माभूत् इत्येतदर्थं हल् प्रथमः हल् ग्रहणम् अपेक्षते। सम्बन्धः तेन प्रथमः हल् इत्यनेन सम्बन्धः। यदि प्रथमः हल् स्वीक्रियते चेत् संयोगान्तस्य लोपः प्राप्त, उखास्रस् इत्यवस्थायां संयोगान्तस्य लोपोऽपि प्राप्तः, स्को संयोगात् ज्वलन्ते च इत्यपि प्राप्तः। संयोगान्तलोपं वारयित्वा बाधित्वा आदौ स्को संयोगात् ज्वलन्ते इत्यस्य अवकाशः भवति। परन्तु इदानीं प्रथम हल् ग्रहणं यदि कुर्मश्चेत् तदानीं हल्याभ्य इति सूत्रेण हल्यापः सो इति सूत्रेणैव सोः लोपे कृते इदानीम् आदिसकारस्य लोपप्रसङ्गः नास्ति, लोपप्रसङ्गः नास्ति। तस्मात् इदं वार्तिकं यदि प्रत्याख्यायते, दत्त्वं वस्वादिषु दत्त्वं सिद्धम् इति वार्तिकं यदि प्रत्याख्यायते चेत् तदानीं हल् ग्रहणमपि अपेक्षत एव, हल् ग्रहणमपि अपेक्षत एव। तस्मात् तर्हि हल्ङ्यापः सोः इति सूत्रम् अस्ति। ज्ञापोः सो इति सूत्रम् आदौ उक्त्वा अनन्तरम् अस्य वार्तिकस्य प्रत्याख्यान प्रसङ्गे, प्रत्याख्यानवेलायां यदि प्रत्याख्यानं कुर्मः तदानीं हल्पदमपि, प्रथमहल्पदमपि अपेक्षत एव, प्रथमहल्पदमपि अपेक्षत एव। तदानीं न्यासः कथं भवति? हल्ङ्यापः सो, हल्ङ्यापः सोः इति एवं भवतु। अपेक्षते अवकाशः अपेक्षते 15 निमेषाः।
अयं कश्चन घट्टः समाप्तः अतः चिन्तनवेदान्तशास्त्रागच्छति